श्री हनुमान द्वादश नाम स्तोत्रम्। हनुमान अंजनी सूनो वायुपुत्रो महाबल रामेष्ट फाल्गुनसखः पिंगाक्षो मितविक्रमो उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेन् तस्य सर्वभयं नास्ति रणे च विजयी भवेन्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमान अंजनी सूनो वायुपुत्रो महाबल रामेष्ट फाल्गुनसखः पिंगाक्षो मितविक्रमो उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेन् तस्य सर्वभयं नास्ति रणे च विजयी भवेन्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमान अंजनी सूनो वायुपुत्रो महाबल रामेष्ट फाल्गुनसखः पिंगाक्षो मितविक्रमो उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेन् तस्य सर्वभयं नास्ति रणे च विजयी भवेन्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमान अंजनी सूनो वायुपुत्रो महाबल रामेष्ट फाल्गुनसखः पिंगाक्षो मितविक्रमो उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेन् तस्य सर्वभयं नास्ति रणे च विजयी भवेन्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमान अंजनी सूनो वायुपुत्रो महाबल रामेष्ट फाल्गुनसखः पिंगाक्षो मितविक्रमो उदधिक्रमणश्चैव सीताशोकविनाशना लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मना स्वापकाले प्रबोधे च यात्राकाले च यः पठेन् तस्य सर्वभयं नास्ति रणे च विजयी भवेन्। राजद्वारे गह्वरे च भयं नास्ति कदाचन।